श्रीलक्ष्मीनारायणस्तोत्रम्। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखिप्रकृष्टो ह्यरसाणिपालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति अस्तोकदिव्याध्वरवेदिभोग्ये जानेग्रहारे तव भाग्यमेतत् इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजादुजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणं त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्च्युत्तराचोत्तमतां प्रणीता यज्ञैर्हि सञ्जैः किल यायजूकैः अत्र्यन्ववायान्वयविद्यदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः श्रीवादिहंसाबुधसूरिवर्य वंसावतंसैः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यरसाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्सव यमप्ययं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्धिन् देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे कल्याणकुल्याकमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात् कल्याणकुल्यामृतवाहनीस्तात् यूपः समुच्छ्रायमुपैतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बेत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनि वर्धमानो दभ्रं परं धाम समाश्रितोऽसि अधभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयाः विधिप्रणीते सुभगे स्वमेधे समुद्भवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरहव्यभोक्ता। नयत्यहो तान् स्वपुरम् अस्मदेवः। कलिः प्रदुष्टः कवयोऽपि नष्टाः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै। परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षैः। श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपैतु। देवः समाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातु। अत्र्यन्ववाये जनिमेत्य सेवा रतेन मा वासरघुत्तमेन। भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतनं निर्मितं रक्षितां यागशालाञ्च दृष्ट्वा तुष्टिं भजेमहि। त्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखिप्रकृष्टो ह्यरसाणि पालै। नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः। नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति। अस्तोकदिव्याध्वरवेदिभोग्ये जानेग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र। यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजादुजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायणं त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः। कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किं। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था। ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्च्युत्तराचोत्तमतां प्रणीता। यज्ञैर्हि सञ्जैः किल यायजूकैः अत्र्यन्ववायान्वयविद्यदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः श्रीवादिहंसा बुधसूरिवर्य वंसावतंसैः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यरसाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे। पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्सव। यमप्ययं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्धिन्। देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे। कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं। क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात्। कल्याणकुल्यामृतवाहनीस्तात् यूपः समुच्छ्रायमुपैतु भूयः। त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्चीघटाम्बेत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः। यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि। दभ्रेतरे धामनि वर्धमानो दभ्रं परं धाम समाश्रितोऽसि। अधभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयाः। विधिप्रणीते सुभगे स्वमेधे समुद्भवन् श्यामलहव्यवाहः। अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरम् अस्मदेवः। कलिः प्रदुष्टः कवयोऽपि नष्टाः कल्याणकुल्याप्यमृतेन हीना। जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि। पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा। पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षैः। श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपैतु। देवः समाराधन सम्प्रहृष्टः अभीष्टदायी सततं विभातु। अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघुत्तमेन। भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतनं निर्मितं रक्षितां यागशालाञ्च दृष्ट्वा तुष्टिं भजेमहि। त्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः। मखिप्रकृष्टो ह्यरसाणि पालै नारायणो यत विभाति लक्ष्म्या। आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः। आसास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या। श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः। सत्सम्प्रदायावनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति। अस्तोकदिव्याध्वरवेदिभोग्ये जाने ग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र। यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजादुजत्वं प्रतिपद्यमानाः। भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायणं त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः। कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किं। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था। ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव। काञ्च्युत्तराचोत्तमतां प्रणीता। यज्ञैर्हि सञ्जैः किल यायजूकैः। अत्र्यन्ववायान्वयविद्यदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः श्रीवादिहंसाबुधसूरिवर्य वंसावतंसैः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तोऽग्रहारोह्यरसाणिपालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्सव। यमप्ययं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्धिन् देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे कल्याणकुल्याकमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात् कल्याणकुल्यामृतवाहनीस्तात् यूपः समुच्छ्रायमुपैतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्चीघटाम्बेत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनि वर्धमानो दभ्रं परं धाम समाश्रितोऽसि अधभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयाः विधिप्रणीते सुभगे स्वमेधे समुद्भवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरम् अस्मदेवः कलिः प्रदुष्टः कवयोऽपि नष्टाः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षैः श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपैतु देवः समाराधन सम्प्रहृष्टः अभीष्टदायी सततं विभातु। अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघुत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतनं निर्मितं रक्षितां यागशालाञ्च दृष्ट्वा तुष्टिं भजेमहि। त्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखिप्रकृष्टो ह्यरसाणिपालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति अस्तोकदिव्याध्वरवेदिभोग्ये जानेग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः। त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजादुजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः। विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणं त्वं रमया समेतः। प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं। यूपोज्ज्वलं स्तम्भमवेक्षसे किं यज्ञस्य साक्षी स्थिर एव लोके। यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः। विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्च्युत्तराच्योत्तमतां प्रणीता। यज्ञैर्हि सञ्जैः किल यायजूकैः अत्र्यन्ववायान्वयविद्यदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः। श्रीवादिहंसा बुधसूरिवर्य वंसावतंसैः किल विप्रवर्यैः। श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यरसाणिपालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे। पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्सव। यमप्ययं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्धिन्। देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे। कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं। क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात्। कल्याणकुल्यामृतवाहनीस्तात् यूपः समुच्छ्रायमुपैतु भूयः। त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्चीघटाम्बेत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः। यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि। दभ्रेतरे धामनि वर्धमानो दभ्रं परं धाम समाश्रितोऽसि। अधभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयाः। विधिप्रणीते सुभगे स्वमेधे समुद्भवन् श्यामलहव्यवाहः। अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरम् अस्मदेवः। कलिः प्रदुष्टः कवयोऽपि नष्टाः कल्याणकुल्याप्यमृतेन हीना। जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि। पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा। पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षैः। श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपैतु। देवः समाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातु। अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघुत्तमेन। भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतनं निर्मितं रक्षितां यागशालाञ्च। दृष्ट्वा तुष्टिं भजेमहि। त्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखिप्रकृष्टो ह्यरसाणि पालै नारायणो यत विभाति लक्ष्म्या आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति अस्तोकदिव्याध्वरवेदिभोग्ये जाने ग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजादुजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणं त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्च्युत्तराचोत्तमतां प्रणीता यज्ञैर्हि सञ्जैः किल यायजूकैः अत्र्यन्ववायान्वयविद्यदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः श्रीवादिहंसाबुधसूरिवर्य वंसावतंसैः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यरसाणि पालै प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्सव। यमप्ययं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्धिन् देवाधिराजोऽप्ययदीक्षितोऽसौ कूटस्थ एवाभवदत्रिगोत्रे कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात् कल्याणकुल्यामृतवाहनीस्तात् यूपः समुच्छ्रायमुपैतु भूयः त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्चीघटाम्बेत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धामनि वर्धमानो दभ्रं परं धाम समाश्रितोऽसि अधभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयाः विधिप्रणीते सुभगे स्वमेधे समुद्भवन् श्यामलहव्यवाहः अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरम् अस्मदेवः। कलिः प्रदुष्टः कवयोऽपि नष्टाः कल्याणकुल्याप्यमृतेन हीना जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि। पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षैः। श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपैतु। देवः समाराधन सम्प्रहृष्टः अभीष्टदायी सततं विभातु। अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरघुत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतनं निर्मितं रक्षितां यागशालाञ्च दृष्ट्वा तुष्टिं भजेमहि। श्रीनिवासराघवन् विरचितं श्रीलक्ष्मीनारायणस्तोत्रं सम्पूर्णम्। त्यव्रतक्षेत्रललामभूतो बाहासरित्तीरविराजमानः मखिप्रकृष्टो ह्यरसाणि पालै नारायणो यत विभाति लक्ष्म्या। आत्रेयगोत्राम्बुधिपूर्णचन्द्रैः आचारशीलैरभितो वरिष्ठैः आशास्यमानः परभक्तियुक्तैः नारायणो भाति सहैव लक्ष्म्या। श्रीवैष्णवाग्रेसरमाननीयाः आचार्यवर्या जगति प्रसिद्धाः सत्सम्प्रदायावनबद्धदीक्षाः त्वया प्रदाता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवाफलमामनन्ति। अस्तोकदिव्याध्वरवेदिभोग्ये जाने ग्रहारे तव भाग्यमेतत्। इष्टार्थसिद्ध्यै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः। त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रैकजनिप्रकृष्टाः द्विजादुजत्वं प्रतिपद्यमानाः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायणं त्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्षसे किं। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था। ततोऽभिजाता वसतोऽग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्च्युत्तराच्चोत्तमतां प्रणीता। यज्ञैर्हि सञ्जैः किल यायजूकैः अत्र्यन्ववायान्वयविद्यदग्र्यैः सुस्वध्वरैरध्वरवेदिदीप्रैः श्रीवादिहंसा बुधसूरिवर्य वंसावतंसैः किल विप्रवर्यैः श्रीश्रीनिवासाध्वरिभिः प्रतिष्ठां प्राप्तो ग्रहारो ह्यरसाणि पालै। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधत्सव। यमप्ययं प्राह्वयति स्म हृष्टो वरप्रदो वारणशैलमूर्धिन् देवाधिराजोपयदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययूपः। कार्श्यं कुतः प्राप न वेद्मि तत्त्वं। क्षमस्व सर्वानपराधवर्गान् हृद्यै समीक्षस्व सुधाकटाक्षात्। कल्याणकुल्यामृतवाहनीस्तात् यूपः समुच्छ्रायमुपैतु भूयः। त्वदीयधामोज्ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्चीघटाम्बेत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखाः कवीन्द्राः। यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि। दभ्रेतरे धामनि वर्धमानो दभ्रं परं धाम समाश्रितोऽसि। अधभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयाः। विधिप्रणीते सुभगे स्वमेधे समुद्भवन् श्यामलहव्यवाहः। अस्तोकभोग्याध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरम् अस्मदेवः। कलिः प्रदुष्टः कवयोऽपि नष्टाः कल्याणकुल्याप्यमृतेन हीना। जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि। पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णा। पूता वयं ग्रामसुनामधृत्या वसेम नारायण ते कटाक्षैः। श्रीसूक्तहोमेन कृतेन भक्त्या ग्रामः समृद्धिं सकलामुपैतु। देवः समाराधनसम्प्रहृष्टः अभीष्टदायी सततं विभातु। अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावास रघुत्तमेन। भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके। लक्ष्मीनारायणं देवं मन्दिरं नूतनं निर्मितं रक्षितां यागशालाञ्च दृष्ट्वा तुष्टिं भजेमहि। श्रीनिवासराघवन् विरचितं श्रीलक्ष्मीनारायणस्तोत्रं सम्पूर्णम्।